अथ नवमोऽध्यायः श्रीशुक उवाच तेऽन्योन्यतोऽसुरापात्रं हरन्तस्त्यक्तसौहृदाः क्षिपन्तो दस्युधर्माण आयान्तीं ददृशुस्त्रियम् अहो रूपमहो धाम अहो अस्य नवं वयः इति ते तामभिद्रुत्य पप्रच्चो जातहृच्चयाः का त्वं कञ्जपलाशक्षे कुतो वा किं चिकीर्षसि कस्यासि वद वामोरो मत्नन्तीव मनांसिनः न वयं त्वामरैर्दैत्यैः सिद्धगन्धर्वचारणैः नास्पृष्टपूर्वां जानीमो लोकेशैश्च कुतो नृभिः नूनं त्वं विधिना सुब्रूः प्रेषितासि शरीरिणां सर्वेन्द्रियमनप्रीतिं विधातुं सघृणेन किं सा त्वं न स्पर्धमानानाम् एकवस्तुनि मानिनि ज्ञातीनां बद्धवैराणां संविधत्स्व सुमध्यमे वयं कश्यपदायादा भ्रातरकृतपौरुषाः विभजस्व यथा न्यायं नैव भेदो यथा भवेत् इत्युपामन्त्रितो दैत्यैर्मायायोषित्वपुर्हरिः प्रहस्य रुचेरापाङ्गैर्निरीक्षन्निदमब्रवीत् श्रीभगवानुवाच कथं कश्यपदायादाः पुंश्चल्यां मयि सङ्गताः विश्वासं पण्डितो जातो कामिनीषो न यातिः सालावृकाणां स्त्रीणां च स्वैरिणीनां सुरद्विषः सख्यान्याहुरनित्यानि नूत्नं नूत्नं विचिन्वतां श्रीशुक उवाच इति ते क्ष्वेलितैस्तस्य आश्वस्तमनसोऽसुराः जहसोर्भावगम्भीरं ददोश्चामृतभाजनम् ततो गृहीत्वामृतभाजनं हरेर् बभाष एष स्मितशोभया गिरा यद्यप्युपेतं क्वच साध्वसाधु वा कृतं मया वो विभजे सुधामिमाम् इत्यभिव्याहृतं तस्य आकर्ण्यासुरपुङ्गवाः अप्रमाणविधस्तस्यास्तत्तथेत्यन्वमंसत अतोपोष्य कृतस्नाना उत्त्वा च हवेशानलं दत्त्वा गोविप्रभूतेभ्यः कृतस्वस्त्ययनाद्विजैः यथोपजोषं वासांसि परिधाया हतानि ते कुशेषु प्राविशन् सर्वे प्रागग्रेष्वभिभूषिताः प्राङ्मुखेषूपविष्टेषु सुरेषूदितिजेषु च धूपामोदितशालायां जुष्टायां माल्यदीपकैः तस्यां नरेन्द्रकरभोरुषद्रुकूल
श्रोणीतटालसगतेर्मदविह्वलाक्षी सा कूजति कनकनूपुरशिञ्जितेन कुम्भस्तनीकलशपाणिरथाविवेश तां श्रीसखीं कनककुण्डलचारुकर्ण नासाः कपोलवदनां परदेवताख्याम् संवीक्ष्य सम्मुहुरोत्स्मितवीक्षणेन देवासुरविगलितस्तनपट्टिकान्ताम् असुराणां सुधादानं सपा असुराणां सुधादानं सर्पाणामिव दुर्णयम् मत्वा जाते नृशंसानां नत्तां व्यभजदच्युतः कल्पयित्वा पृथक् पङ्क्तेर्उभयेषां जगत्पतिः तांश्चोपवेशयामास स्वेषु स्वेषु च पङ्क्तिषु दैत्यान् गृहीतकलशो वञ्चयन्नुपसञ्चरैः दूरस्तान् पाययामास जरामृत्योहरां सुधां ते पालयन्तः समयम् असुरास्वकृतं नृप तूष्णीमासन्कृतस्नेहाः स्त्रीविवादजुगुप्सया तस्यां कृताति प्रणयाः प्रणयापायकातराः बहुमानेन च बद्धा नोच्चुक्किञ्चन विप्रियं देवलिङ्गप्रतिच्छन्नः स्वर्भाणुर्देव संसदि प्रविष्टः सोममपि वचन्द्रार्काभ्यां च सूचितः चक्रेण क्षुरधारेण जहार पिबतः शिरः हरिस्तस्य कबन्धस्तु सुधयाप्लावितोपतत् शिरस्त्वमरतां नीतम् अजोग्रहमचीकृप्त शिरस्त्वमरतां नीतम् अजोग्रहमचीलपत् यस्तु पर्वणि चन्द्रार्काभिधावती वैरधीः पीतप्राये मृते देवैर्भगवान् लोकभावनः पश्यतामसुरेन्द्राणां स्वं रूपं जगृहे हरिः एवं सुरासुरगणा समदेशकाल एत्वर्तकर्ममतयोऽपि फले विकल्पाः त्रामृतं सुरगणाफलमञ्जसापु यत्पादपङ्कजरजश्रयणान्न दैत्याः यद्युज्यते सुवसुकर्म मनोवचोभिर्देहात्मजादिषु नृभिस्तदसत्पृथक्त्वात् तैरेव सद्भवति यत् क्रियते पृथक्त्वात् सर्वस्य तद्भवति मूलनिषेचनं यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् अष्टमस्कन्धे अमृतमथने नवमोऽध्यायः